कुंभमर्ग्याम्बुलास्तेन संरोक्ष्य ओम ह्रीं आधारशक्तये नमः अनकूर्मशिलासीनां क्षीरोदशितविग्रहः मूलबीजाङ्कुराकार ओम ह्रीं आधारशक्तये नमः ओम ह्रीं अनन्ताय नमः ओम ह्रीं महापद्माय नमः प्रत्येकन्दं कलान्देके नालकं भावकण्डकं शुद्धमाया महापद्मम् अनेकदलसङ्कुलम् अनन्दं नीलसङ्गासं सकस्रपणिमण्डितं हृदयाञ्जलि संयुक्तं मेघवक्त्रं चतुर्भुजा आग्नेयादि सपर्यन्तं कोणे रुचिताक्रमम् ओम ह्रीं धर्माय नमः ओम ह्रीं चिने रक्तं बीजं मुख्यपदाः बीजकृष्णमरुक्तिसि कात्रिकान् परियप्रज्ञान नक्रोदोषमात्सल्यं नरोदोनासुभामतिः भवन् जगदपुञ्जानां भक्तानां श्रीशोक्तञ्जवेत्सदा सरसिजलये सरोजगस्थे धवलधरां सुखगन्धमाल्य सौरे